ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಒಂದು ಅಪರೂಪದ ಯೋಗ ಇವತ್ತು ಬಂದಿದೆ. ಈ ತರಹದ ಯೋಗ ಹಲವು ತಿಂಗಳ ನಂತರ ಬಂದಿರುವುದು. ಈ ಯೋಗ ಯಾವುದಂದ್ರೆ ಬುಧವಾರದ ದಿನ ಸಿದ್ಧಿಯೋಗ ಬಂದಿದೆ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಕಾರ್ಯಸಿದ್ಧಿ ಸಿದ್ಧಿವಿನಾಯಕ ದೇವರ ಒಂದು ವಿಶೇಷ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಕೇಳುವುದ್ರಿಂದ ಸರ್ವ ವಿಘ್ನ ನಾಶವಾಗ್ತದೆ, ಸರ್ವ ಕಾರ್ಯ ಸಿದ್ಧಿಯಾಗ್ತದೆ, ಸರ್ವಜಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಮತ್ತು ಸಂಕಷ್ಟಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ. ಜೊತೆಗೆ ಈ ಮಂತ್ರ ಭೌತಿಕ ಆಸೆಗಳ ಪೂರೈಕೆ, ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನೋದಯ, ಶಾಂತಿ ಮತ್ತು ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಗೂ ಸಹಾಯ ಮಾಡ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಜಯದುರ್ಗಾ ತಾಯಿಯ ಮೈಬಣ್ಣ ಯಾವುದು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ಕಪ್ಪು. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶ್ರೀದೇವಿ HS. ಶ್ರೀದೇವಿಯವರೇ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಸಿದ್ಧಿವಿನಾಯಕದಲ್ಲಿ ಸಿದ್ಧಿ ಯಾರು? ಎ ವಿನಾಯಕ ದೇವರ ಸಹೋದರಿ, ಬಿ ವಿನಾಯಕ ದೇವರ ತಾಯಿ, ಸಿ ವಿನಾಯಕ ದೇವರ ಅತ್ತೆ, ಡಿ ವಿನಾಯಕ ದೇವರ ಪತ್ನಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಕಾರ್ಯಸಿದ್ಧಿ ಸಿದ್ಧಿವಿನಾಯಕ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ಓಂ ನಮೋ ಸಿದ್ಧಿವಿನಾಯಕಾಯ ಸರ್ವಕಾರ್ಯಕರ್ತ್ರೇ ಸರ್ವವಿಘ್ನ ಪ್ರಶಮನಾಯ ಸರ್ವರ್ಜಯ ವಶ್ಯಕರಣಾಯ ಶ್ರೀಂ ಓಂ ಸ್ವಾಹಾ. ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय। सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ॐ नमो सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वर्जयवश्यकरणाय श्रीं ॐ स्वाहा। ಧನ್ಯವಾದಗಳು.